चतुर्थोऽध्यायः प्रथमः पादः। चतुर्थोऽध्यायः प्रथमः पादः। चतुर्थोऽध्यायः प्रथमः पादः। ज्ञाप्रातिपदिकात् ज्ञाप्रातिपदिकात् स्वौजसमोच्छष्टाभ्याम्भिस्गेभ्याम्भ्यस्कसोऽसाङ्ज्ञोऽसुप् स्वौजसमोच्छष्टाभ्याम्भिस्गेभ्याम्भ्यस्गसिभ्याम्भ्यस्गसोऽसाङ्ज्ञोऽसुप् स्वौजसमोच्छष्टाभ्याम्भिस्गेभ्याम्भ्यस्गसिभ्याम्भ्यस्गसोऽसाङ्ज्ञोऽसुप् स्त्रियाम् अजाद्यतष्टाप् ऋण्येभ्योऽङि उगितश्च वनोरच पादोन्यतरस्याम् टाब्रचि न षट्स्वस्रादिभ्यः मनः अनोबहुव्रीहेः दावुभाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्ढाणै द्वयसजदध्नै मात्रस्तयप्ठक्ठैकैकवरपः ययश्च प्राचांश्वस्तद्धितः सर्वत्र लोहितादिकथन्तेभ्यः कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे द्विगोः अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुके काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेन्यतरस्याम् बहुव्रीहेरूधसोऽङ्गीष् संख्याव्ययादेर्ङीप् दामहायनान्ताच्च अन उपधालोपिनोन्यतरस्याम् नित्यं संज्ञाच्छन्दसोः केवलमामकभागधेयपापापरसमानार्यकृतसुमङ्गलभेषजाच्च रात्रेश्चाजसौ अन्तर्वत्पतिवतोर्नुक् पत्युर्नो यज्ञसंयोगे विभाषा सपूर्वस्य नित्यं सपत्न्यादिषु ऊतक्रतोरैच वृषाकप्यग्निकुसितकुसीदानामुदात्तः मनोरव्व वर्णादनुदात्तत्वोपधात्तो नः अन्यतोऽङीष् षिद्गौरादिभ्यश्च जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबरात् वृत्यमत्रावपना कृत्रिमाश्राणा स्थौल्यवर्णानाच्छादना यो विकारमैथुनेच्छा केशवेशेषु जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबरा वृत्यमत्रावपना कृत्रिमाश्राणा स्थौल्यवर्णानाच्छादन यो विकारमैथुनेच्छा केशवेशेषु जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबरा वृत्यमत्रावपना कृत्रिमाश्राणा स्थौल्यवर्णानाच्छादना यो विकारमैथुनेच्छा केशवेशेषु शोणात् प्राचाम् वोतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम्
पुण्योगादाख्यायां पुण्योगादाख्यायाम् इंद्रवरुण भव शर्व रुद्र मृड हिमारण्य यव यवन मातुलाचार्याणामानुक् इन्द्रवर्ण भव शर्व रुद्र मृड हिमारण्य यवयवन मातुलाचार्याणामानुक् इन्द्रवर्ण भव शर्व रुद्र मृड हिमारण्य यवयवन मातुलाचार्याणामानुक् क्रीतात्कर्ण पूर्वात् क्रीतात्करणपूर्वात् तादल्पाख्यायां तादल्पाख्यायां बहुव्रीहेश्चान्तोदात्तात् बहुव्रीहेश्चान्तोदात्तात् अस्वाङ्गपूर्वपदाद्वा अस्वाङ्गपूर्वपदाद्वा स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् स्वाङ्गाचोपसर्जनादसंयोगोपधात् नासिकोदरोष्ठजङ्घादन्तकर्णशृङ्गाच्च न क्रोडादिबहुवचः सह नैविद्यमानपूर्वाच्च नखमुखात् संज्ञायां दीर्घजिह्वी च छन्दसि दिक्पूर्वपदाङ्गे वाहः सख्यश्वेति भाषायां जातेरस्त्रीविषयादयोपधात् पाककर्णपर्णपुष्पफलमूलबालोत्तरपदाच्च इतो मनुष्यजातेः ऊङ्गुतः बाह्वन्तात् संज्ञायां पङ्गोश्च ऊरोत्तरपदादौपम्ये संहितशफलक्षणवामादेश्च कद्रुकमण्डलवोश्छन्दसि संज्ञायां शारङ्गरवाद्ययोङ्गीन् यङश्च आवट्याच्च तद्धिताः योनस्तिः अणयोर्नार्षयोर्गुरुपोत्तमयोश्यङ्गोत्रे गोत्रावयवात् क्रोड्यादिभ्यश्च दैवीयज्ञशोचिवृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्यां समर्थानां प्रथमाद्वा प्राग्दीव्यतोन् अश्वपत्यादिभ्यश्च दित्यदित्यादित्यत्पत्युत्तरपदान्यः उत्सादिभ्यों स्त्रीपुंसाभ्यां नैस्नयो भवनात् द्विगोर्लुगनपत्ये गोत्रे लुगचि योनिलुक् फक्फियोरन्यतरस्यां तस्यापत्यम् एको गोत्रे गोत्राद्यून्यस्त्रियां अत इ बाह्वादिभ्यश्च सुधातुरकं च गोत्रे कुञ्जादिभ्यश्च फै नडादिभ्यः फक् हरितादिभ्यो यः यञ्योश्च शरद्वच्छुनकदर्भात् भृगुवत्साग्रायणेषु द्रोणपर्वतजीवन्तादन्यतरस्यां अनृष्यानन्तर्ये विदादिभ्यों गर्गादिभ्यो मधुब्बभ
मधुबभ्रवोर्ब्राह्मणकौशिकयोः मधुबभ्रुवोर्ब्राह्मणकौशिकयोः मधुबभ्रुवोर्ब्राह्मणकौशिकयोः कपिबोधादाङ्गिरसे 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 वतण्डाच्च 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 लुक्स्त्रियां लुक्स्त्रियाम् अश्वादिभ्यः फै अश्वादिभ्यः फै भर्गात्रैगर्ते भर्गात्रैगर्ते शिवादिभ्योन् अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः ऋष्यन्धकवृष्णिकुरुभ्यश्च ऋष्यन्धकवृष्णिकुरुभ्यश्च मातुरुत्सङ्ख्यासम्भद्रपूर्वायाः मातुरुसङ्ख्यासम्भद्रपूर्वायाः कन्यायाः कनीन च विकर्णशुङ्गच्छगलाद्वत्सभरद्वाजात्रिषु विकर्णशुङ्गच्छगलाद्वत्सभरद्वाजात्रिषु पीलायावा ढक् च मण्डूकात् स्त्रीभ्यो ढक् द्व्यचः इतश्चानीयः शुभ्रादिभ्यश्च विकर्णकुशीतकात् काश्यपे भ्रुवोवुक् च कल्याण्यादीनामिनं कुलटायावा चटकाया ऐरक् गोधायाढ्रक् आरगुदीचाम् क्षुद्राभ्यो वा पितृष्वसुष्ठन् ढकिलोपः मातृस्वसुश्च चतुष्पाद्भ्योढै दृष्ट्यादिभ्यश्च राजश्वश्राद्यत् क्षत्राद्खः कुलात्खः अपूर्वपदादन्यतरस्यां यड्ढकयौ महाकुलादैखयौ दुष्कुलाढ्ढक् स्वसुश्चः भ्रातुर्व्यच्च व्यंसपत्ने रेवत्यादिभ्यष्ठक् गोत्रस्त्रियाः कुत्सनेन च वृद्धाष्ठक् सौवीरेषु बहुलं फेष्छ च फाण्टाहृतिमिवताभ्यां न फियौ कुर्वादिभ्योऽन्यः सेनान्तलक्षणकारिभ्यश्च उदीचामि तिकादिभ्याफि कौसल्यकार्मार्याभ्यां च अणोद्व्यचः उदीचां वृद्धादगोत्रात् वाकिनादीनां कुक् च पुत्रान्तादन्यतरस्यां प्राचामवृद्धात्फिन् बहुलं मनोर्जाता वञ्यतो शुक् च अपत्यं पौत्रप्रभृतिगोत्रम् जीवति तु वंशे युवा भ्रातरि च ज्यायसि वान्यस्मिन् सपिण्डे स्थविरतरे जीवति जनपदशब्दात् क्षत्रियादै साल्वेयगान्धारिभ्यां च द्वयमगधकलिङ्गसूरमसादन् वृद्धेत्कोसलाज्यादाय्यं कुरुणादिभ्योऽण्यः साल्वावयवप्रत्यग्रथकलकूटाश्मकादि
सकलकूटाश्मकादि ते तद्राजाः ते तद्राजाः कम्बोजाल्लुक् कम्बोजाल्लक् स्त्रियामवन्ति कुन्तिकुरुभ्यश्च स्त्रियामवन्ति कुन्तिकुरुभ्यश्च अतश्च अतश्च न प्राच्यभर्गादियो धेयादिभ्यः न प्राच्यभर्गादियो धेयादिभ्यः